आज्ञा जय जगन्नाथ। हरि बोला, हरि हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला, हरि हरि बोला। त्रिनाथं जगतामधीशं चिदं स्वरूपं श्रीनीलगोत्राधिपतिवरेण्य सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यम्। ओम श्री परमात्मने नमः। तो पंचदशोऽध्यायः श्री पुरुषोत्तम योग श्री भगवानुवाच ऊर्ध्वमूलमहस्ताखमस्मत्थं ब्रह्मणत्रयम् तन्नाम चिरस्य परिणानि यस्तन्मेव सवेदवीत् अधाश्च ऊर्ध्वं प्रसुतास्तस्य शाखा तथा पदं तत्परिमागितस्मिन् प्रकृति हरि बोला, हरि हरि बोला, हरि हरि बोला। गृहेद्वैतानि संजाते वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ध्यानमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं मापे भुञ्जानं मा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः संभवनवस्थितं चक्नो प्राकृतात्मानो नैयपश्यन्ति चेतसः कदादित्वं गतं तेजो जगद्भासयतेऽखिलं गच्छन् रामसि यच्चाग्नो तत्तेजो विद्यवामगम् रामाविश्वच भूतानि धारयामि हमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं निहमास्थितः प्राणप्राणस्तमाज च सर्वश्च